आत्मसद्भाव प्रतिपादन उपक्रमे विधि स्वरूपं वाक्यम् आत्मा अस्माभिः ज्ञातव्यः। आत्मज्ञानं तावत् उपनिषदा एव भवेत्। उपनिषदा विधिवत् आत्मज्ञानं यदि भवति तदेव आत्मज्ञानं क्रतौ उपयुज्यते इति सिद्धान्तः उक्तः। आत्मसद्भावं प्रतिपादयति उपनिषत्। आत्मसद्भावो नाम देहाद्यतिरिक्तः आत्मा इति। आत्मा अवारे द्रष्टव्यः इति वाक्यमस्ति। तद्वाक्यं विधिस्वरूपं वर्तते, विधिवत् भवति। आत्मा अस्ति इति वक्तव्यं। विधानं कथं कर्तुं शक्यते? आत्मनः विधानम्, आत्मा नित्यः, तस्य विधिः न भवितुमर्हति। परन्तु आत्मा ज्ञातव्यः। आत्मसद्भाव प्रतिपादन उपक्रमे आत्मा अस्ति इति प्रतिपादनार्थम् आरम्भे आत्मावारे द्रष्टव्यः इति आरब्धवान्। विधिस्वरूपं वाक्यम् आत्मावारे द्रष्टव्य इत्यादि तत् वक्ष्यमाणस्य अर्थस्य अतिगहनत्वात् महा उपयोगित्वाच्च कथं हि नाम आलस्यं हित्वा श्रद्धाविशेषेण वक्ष्यमाणमर्थं प्रतिपद्येत इत्येतावन्मात्रार्थं तत्र आत्मा द्रष्टव्यः इत्यत्र आत्मदर्शनं न विधीयते। इदं विधिस्वरूपं वाक्यम्। आत्मदर्शनं वा श्रोतव्यः इत्यत्र आत्मश्रवणं वा न विधीयते। देहातिरिक्तः आत्मा ज्ञातव्यः इति अग्रे वक्ष्यति। तदर्थं वक्ष्यमाणः यः अर्थः देहाद्यतिरिक्तः आत्मा इत्यर्थः सः अत्यन्तं गहनः, अत्यन्तम् उपयोगी वर्तते। यदा पारलौकिककर्मानुष्ठानादिषु देहातिरिक्त आत्मनः ज्ञानम् अपेक्षितम् इति कृत्वा श्रद्धाविशेषेण वक्ष्यमाणम् अर्थं भवान् प्रतिपद्येत इति ज्ञापयितुम् एवम् उक्तम्। तस्मात् एतद् ज्ञानं दृष्टोपयोगित्वात् कृत्वर्थम्। दृष्टोपयोगी कृत्वर्थं दृष्टोपयोगित्वात् नाम दृष्टम् उपयोगित्वं वर्तते इत्यर्थः। पारलौकिक फलसाधनेषु कर्मसु देहातिरिक्त अन्यथा जनः न प्रवर्तते। अयं देहस्तु भस्मसात् भविष्यति, पारलौकिक फलं केन अनुभूयेत? तदर्थं तावत् देहाद्यतिरिक्त आत्मा ज्ञातव्यः इति स्थितिः। यानि पुनः इति कर्तव्यता विशेषयुक्तानि उपासनात्मकानि विधीयन्ते। उपासनात्मकानि तत्र ईश्वरविषयकाणि ज्ञानानि विधीयन्ते। आत्मानमेव लोकम् उपासीत सोन्वेष्टव्यः स विजिज्ञासितव्यः। तत्र विधानकाले इति कर्तव्यता विशेषोऽपि तत्र विधीयते। उदाहरणरूपेण तस्मात् ब्राह्मणः पाण्डित्यं निर्विद्य बाल्येन तिष्ठासेत्। बाल्य विशिष्टम् उपासनं तत्र विधीयते। तथैव तमेतं वेदानुवचनेन ब्राह्मणा विविदिशन्ति यज्ञेन दानेन तपसा अनाशकेन इत्यत्र यज्ञादिकर्म विशिष्ट उपासनं विधीयते। यानि पुनः इति कर्तव्यता विशेषयुक्तानि उपासनात्मकानि विधीयन्ते तेषां कृतौ दृष्ट उपयोगाभावात् अदृष्टफलत्वम्। उपासनादिकमपि व्यर्थं नास्ति, अदृष्टं फलं भवति। किं तद् अदृष्टं फलम्? अदृष्टं फलं द्विविधं भवति। अभ्युदयरूपं फलं, निःश्रेयसरूपञ्च। सर्वान् कामान् अवाप्नोति सोष्णुते सर्वान् कामान् इत्यत्र अभ्युदयः उच्यते। कामशब्देन इष्टं विवक्षितम्। इष्टं सर्वं प्राप्नोति इति एकः अर्थः। न स पुनरावर्तते इत्यत्र निःश्रेयसं फलम् उच्यते इति विवेकः। तथा च ग्रन्थकारः एवं वदति, आत्मज्ञानम् उपनिषदा यत् प्राप्यते तत् कृत्वर्थं कृतौ उपयुज्यते। देहाद्यतिरिक्त आत्मज्ञानम् ईश्वरविषयके अपि नोक्तम्। यत्र तु उपासनानि विधीयन्ते, उपासनानां किं फलम् इति चेत् उपासनानां तत्र तत्र उक्तं फलम्। अभ्युदयः फलम् उक्तं चेत् अभ्युदयः फलं। न स पुनरावर्तते इत्यादौ तु उपासनस्य फलं तावत् अपुनरावृत्तिः मोक्षः इति। यत्तु विज्ञानघन एव एतेभ्यः भूतेभ्यः समुत्थाय तान्येव अनुविनश्यति न प्रेत्य संज्ञा अस्ति इति मैत्रेयी ब्राह्मणे उक्तमस्ति।
तत्र भूतचैतन्य मुक्तम् इत्याशङ्क्यते तत् स्वयमेव ब्राह्मणेन अत्र तत्र इदं वाक्यं पूर्वमेव उक्तमस्ति तत्र विज्ञानघन एव एतेभ्यः भूतेभ्यः समुत्थाय इत्यस्य अर्थः कः इति चेत् इत्यनेन ब्राह्मणेन भूतचैतन्यं मुक्तं तत्र भूतेषु चैतन्यम् अस्ति विज्ञानघनः एव एतेभ्यः भूतेभ्यः समुत्थाय चैतन्यं भूतेषु अस्ति इति अनेन ज्ञायते अनन्तरं नश्यति इति उच्यते भूतेषु चैतन्यं स्वीकर्तव्यम् इति अनेन वाक्येन लभ्यते इति पूर्वपक्षः क्रियते अत्र तत् स्वयमेव ब्राह्मणेन अनेन ब्राह्मणेन अत्रैव मा भगवन् मोहान्तं प्रापितवान् पूर्वम् अजरामृतत्वम् अभिधाय अधुना विनाशीत्यभिधानादिति पूर्वपक्षं चोद्याख्यम् उक्त्वा सिद्धान्तपरिहारः उक्तः इति तत्र अयम् आत्मा अजरः अमरः अजरः अमृतः इति पूर्वम् उक्तम् उक्त्वा भवानेव वदति मोहान्तं प्रापितवान् भवान् याज्ञवल्क्यं प्रति वदति सा मैत्रेयी मोहान्तं प्रापितवान् मोहस्य अवधिं प्रापितवान् इत्यर्थः मोहस्य नाशं प्रापितवान् इति न इदानीं मोहं प्रापितवान् किमिति विज्ञानघन एव एतेभ्यः भूतेभ्यः समुत्थाय तान्येव अनुविनश्यति इति कथनेन भवान् किं करोति भूतेषु चैतन्यम् इदानीं वदति भूतानि मरणशीलानि भूतानि जन्यानि आगन्तुकानि शरीरं तु जन्यमेव भवति पूर्वं तु आत्मा अजरः अमृतः इत्युक्तं विरोधः भवति इति प्रश्नः कृतः पूर्वं विनाशी इत्यभिधीयते तान्येव अनुविनश्यति भूतेभ्यः समुत्थाय इदं विज्ञानघनः आत्मा भूतेभ्यः समुत्थाय तान्येव अनुविनश्यति इति कथनेन विज्ञानघनो नाम भूतविशिष्टचेतनः इत्यर्थः भूतविशिष्टचेतनः भूतेभ्यः समुत्थाय भूतानि अनुविनश्यति इति व्याख्यानं कृतम् अधुना विनाशी इति अभिधीयते अनुविनश्यति इति कथनेन पूर्वपक्षं चोद्याख्यम् उक्त्वा सिद्धान्तपरिहारः कृतः कथम् इति चेत् अविनाशी वा अरे अयमात्मा अनुच्छित्ति धर्म अयम् आत्मा विनाशी नास्ति अनुच्छित्ति धर्म तस्य अनुच्छेदः धर्मः भवति इति अस्य ग्रन्थस्य रीत्या अर्थः अस्माकं सिद्धान्तरीत्या अनुच्छित्ति धर्म नाम नित्यभूतज्ञानविशिष्टः इत्यर्थः एतेषां सिद्धान्तरीत्या मया उच्यते सर्वम् अविनाशी वा अरे अयम् आत्मा अनुच्छित्ति धर्म तत्र अनुच्छेदः अस्य धर्मः भवति इत्युक्त्वा कथं तर्हि विनाशवचनम् इत्याशङ्क्य भोः भवता किम् उक्तम् आत्मा अजः अमृतः इति पूर्वम् उक्तम् अमृतत्वस्य तु नाशास्ति वित्तेन इति मोक्षविषये उक्तं किल तत्र अमृतत्वं नाम आत्मनिष्ठमेव उच्यते आत्मनिष्ठम् अमृतत्वं तत्र वित्तेन प्राप्तुं न शक्यते अमृतत्वस्य तु न आशा अस्ति वित्तेन इति पूर्वमुक्तं तदुपरि आत्मावारे द्रष्टव्यः इत्यादिकम् उक्तम् अनन्तरं भूतेभ्यः समुत्थाय तान्येव अनुविनश्यति इति तत्र आत्मनः नाशः उक्तः तत्र प्रश्नः कृतः आत्मनः नाशो नास्ति इति पूर्वम् उक्त्वा इदानीं नाशः कथम् उच्यते इति चेत् तत्र वदति आत्मनः नाशः यद्यपि उक्तः परन्तु वस्तुतः नाशो नास्ति अविनाशी वा अरे अयमात्मा इति मात्रा संसर्गस्तु अस्य भवति इत्युक्तं मात्रा संसर्गस्तु अस्य भवति इति तस्य विवरणं करोति मात्रा नाम कः मात्रा नाम किं मात्रा शब्देन
भूतेन्द्रियाणि धर्माधर्मौ च विकारशब्दवाच्याः उच्यन्ते। मात्राशब्देन भूतानि इन्द्रियाणि धर्माधर्मौ च विकारशब्दवाच्याः उच्यन्ते इति एतदुक्तं भवति। विज्ञानघनः इति शब्दः वर्तते। विज्ञानघनशब्देन ज्ञानशक्तिस्वभावः आत्मा उच्यते। सर्वदा विज्ञानं तु अस्य नास्ति किल, विज्ञानं तु आगन्तुकम्, आत्मा तो नित्यः। तत्र विज्ञानशक्तिः सार्वधिकी नित्या इत्येव व्याख्यानं कृतं। स ह्येतेभ्यः भूतेभ्यः समुत्थाय मुक्तो भूत्वा तान्येव अनुविनश्यति। भूतविनाशात् सोऽपि विनष्टः इव भवति। भूतानां विनाशात् आत्मापि विनष्टः इव भवति इत्यर्थः। भूतस्थो हि असौ स्वयं प्रत्यक्षेण गृह्यते परैश्च शरीरचेष्टालिङ्गक अनुमानेन। भूतेषु नाम इदानीम् अस्माकं शरीरे आत्मा अस्ति, शरीरसम्बद्धः अयं विभुः आत्मा यदा भवति तदानीम् अयम् आत्मा अहम् इति ज्ञायते, अहम् इति ज्ञायते। यदा तावत् अयम् आत्मा भूतस्थो न भवति तदानीं विनष्टः इव भवति। उदाहरणं वदामि, शरीरसम्बन्धाभावे देवदत्तः मृतः इत्युच्यते। आत्मा मृतः इति जनाः चिन्तयन्ति। अनन्तरं परशरीरसम्बन्धी आत्मा अनुमीयते इत्यपि उच्यते। अत्र स्वकीय आत्मा तावत् प्रत्यक्षः, परशरीरसम्बन्धी आत्मा अनुमीयते इति स्थितिः। भूतस्थो हि असौ स्वयं प्रत्यक्षेण गृह्यते परैश्च शरीरचेष्टा लिंगकेन अनुमानेन। मुक्तस्तु प्रमाणपथा अतिवर्तनात् विनष्ट इव भवति। एवं किल, प्रमाणपथ अतिवर्तनात् प्रमाण विषयः न भवति मुक्तः, मुक्तः प्रमाण विषयः न भवति इति कृत्वा सः विनष्टः इव भवति इति अतः विनश्यति इत्युच्यते। तदनन्तरं परकीय आत्मा तस्य चेष्टादिभिः अनुमीयते, स्वकीय आत्मा अहम् इति प्रत्यक्षो भवति। मुक्तात्मा तावत् केन प्रमाणेन ज्ञायते। तदुक्तम् अविनाशी स्वरूपेण पुरुषो यातु नाशिता। अयं पुरुषः स्वरूपेण अविनाशी यातु नाशिता मात्राणां साधिकाराणां भूतादीनाम् असंज्ञिता इति। तदेव न प्रेत्य संज्ञास्ति इत्युक्तम्। मात्राः नाम साधिकाराणां, तत्र मात्रास्पर्शास्तु कौन्तेय शीतोष्ण सुख दुःखदाः इत्यस्ति किल। मात्रा शब्दः वर्तते। मात्रा शब्दः तावत् एतैः एवं व्याख्यायते, भूतानि इन्द्रियाणि धर्माधर्मौ च मात्राः, एते सर्वेपि विकारशब्दवाच्याः। स्पर्श शब्दस्य तु संबंधः इत्यर्थः गीतायां। मात्राणां साधिकाराणाम्, अधिकाराणां नाम अधिकार, तत्र भूतादीनाम् अधिकार शब्देन आरम्भः उच्यते। आरम्भ विशिष्टाः मात्राः भूतादयः, तेषाम् असंज्ञित अज्ञानमेव अत्र विनाश शब्देन उच्यते। किमिदं भूतादीनाम् असंज्ञिता, यदि तावत् न प्रेत्य संज्ञा अस्ति इत्यस्य व्याख्यानं तदा युक्तं। तत्र पृच्छते, न प्रेत्य संज्ञा अस्ति इत्यस्य वर्णनमे इत्यस्य अर्थवर्णनमेव असंज्ञिता इत्युच्यते वा? यदि तावत् न प्रेत्य संज्ञा अस्ति इत्यस्य व्याख्यानं तत् अयुक्तं। न प्रेत्य संज्ञा अस्ति इत्यस्य व्याख्यानमेव असंज्ञित्वम् इत्युच्यते वा इति चेत् न हि न प्रेत्य संज्ञा अस्ति इत्यनेन भूतादीनाम् असंज्ञित्वम् उच्यते। भूतादीनां संज्ञाभावः ज्ञानाभावः उच्यते वा? तत्र ज्ञानविषयत्वाभावः उच्यते इति मया उक्तं। भूतादिकं तावत् मुक्तिकाले न ज्ञायते इति व्याख्यानं मया कृतम्। अत्र पृच्छति असंज्ञिता इत्यस्य ज्ञानाभावः इत्यर्थः इति पृच्छति। तर्हि भूतादीनां ज्ञानं कदापि नास्ति किल। भूतादिषु ज्ञानं कदापि अस्ति वा? नास्ति। आत्मनः एव मुक्तस्य संज्ञाभावः अनेन उच्यते। प्रेत्य मुक्तस्य मुक्त्वा न संज्ञा अस्ति, ज्ञानं नास्ति इत्यर्थः।
अस्माकं ज्ञानं नास्ति इत्यर्थो न, तस्य ज्ञानं नास्ति इत्यर्थः, मुक्तस्य ज्ञानं नास्ति इत्यर्थः, तस्यैव उपायाभावेन। यतः तत् केन कं पश्येत् इत्युक्तम्, इन्द्रियाणि न सन्ति, देहः नास्ति, तस्य उपायः नास्ति, ज्ञानोपायः नास्ति, तस्य कथं ज्ञानं भवेत् इति। तत् केन कं पश्येत् इत्यादिना विज्ञातारमरेकेन विजानीयात् इत्यन्तेन विज्ञानाभाव उपपादनात्। तथा च न प्रेत्य संज्ञास्ति इत्यनेन तु मुक्तस्य ज्ञानं नास्ति इत्युच्यते। ज्ञानविषयत्वं नास्ति इति नोच्यते। भवता तु ज्ञानविषयत्वं नास्ति इति व्याख्यानं कथं क्रियते? सत्यं नेदमस्य व्याख्यानं न प्रेत्य संज्ञास्ति इत्यस्य ज्ञानविषयत्वं नास्ति इति व्याख्यानं नास्ति। प्रकरणार्थ उपसंहारस्तु अयं, यतः एवं पूर्वोक्तेन न्यायेन भूतचैतन्यं न संभवति, ब्राह्मणेनापि तथैव उक्तं। पूर्वोक्तन्यायेन भूतेषु चैतन्यं नास्ति। पूर्वोक्तन्यायेन बहुधा अस्माभिः प्रतिपादितं किल, शरीरे चैतन्यं नास्ति इति पूर्वमुक्तं किल। तस्मात् भूतेन्द्रियाणाम् असंज्ञत्वम् अचैतन्यं, भूतानाम् इंद्रियाणाम् असंज्ञिता अचैतन्यं भवति। अन्यस्तु तेभ्यः नित्यश्चेतनः, अन्यस्तु तेभ्यः नित्यः चेतनः तस्य स्वर्गगमन संभवात् न स्वर्गं लोकं याति इत्यस्य प्रत्यक्ष विरोधः। तत्र तेभ्यः नित्यश्चेतनः, अन्यस्तु तेभ्यो नित्यः, तेभ्यः अन्यः नित्यश्चेतनः तस्य स्वर्गगमनं संभवति। अतः स्वर्गं लोकं याति इत्यस्य प्रत्यक्ष विरोधः न भवति। आरब्धं कुत्र आरब्धम् इदं प्रकरणं ज्ञायते? स एष यज्ञायुधि यजमानः अंजसा स्वर्गं लोकं याति इत्यत्र विरोधः वर्तते। यज्ञायुधि इत्यनेन शरीरमेव उच्यते, यज्ञायुधि इत्यनेन शरीरमेव उच्यते। शरीरस्य कथं गमनं भवति इति पृष्ट्वा तत्र शरीरस्य गमनमत्र नोच्यते। आयुधानि तावत् शरीरे भवेयुः, यज्ञायुधानि। तथापि आत्मविषये उच्यते, आत्मा शरीरातिरिक्तः इत्यारभ्य इदम् उक्तमस्ति। एतावत् पर्यन्तं किम् उक्तं ज्ञायते? औत्पत्तिकस्तु शब्दस्य अर्थेन सम्बन्धः इति सूत्रं व्याख्यातं विस्तरेण। इतः परं शब्द अनित्यत्वं खण्ड्यते, शब्द नित्यत्वम् उच्यते कर्मैके तत्र दर्शनात्। पूर्वपक्ष सूत्रम् अस्थानात् करोति शब्दात् इति इदं शब्द नित्यत्वाधिकरणं वार्तिके सम्यक् व्याख्यातम्। एकैकस्यापि सूत्रस्य व्याख्यानं वर्तते। सूत्रकारः वार्तिककारः औत्पत्तिकसूत्रपर्यन्तं व्याख्यानं कृतवान्। तत्र एकैकं सूत्रमस्ति, एकैकस्मिन् अधिकरणे एकैकं सूत्रमस्ति। यथा तत्र शारीरके तत्तु समन्वयादिति पर्यन्तम् एकैकं सूत्रमेव अस्ति अधिकरणे। ईक्षतेर्नाशब्दमिति इत्यत्र तु बहूनि सूत्राणि सन्ति किल। ईक्षतेर्नाशब्दमिति एकसूत्रमेव अधिकरणं नास्ति कस्यापि सिद्धान्ते। ईक्षतेर्नाशब्दम् अनन्तरसूत्रं किम् अस्ति? गौणश्चेनातु शब्दात् ईक्षतेर्नाशब्दम् इति। एवञ्च अत्र वार्तिके सर्वेषां सूत्राणां व्याख्यानं वर्तते श्लोकरूपेण। शब्दस्य अर्थप्रत्यायकत्वं स्वाभाविकम् इति यदुक्तं तद् आक्षिप्यते। शब्दस्य अर्थप्रत्यायकत्वं स्वाभाविकम् इति यदुक्तं तत् आक्षिप्यते। शब्दस्य अनित्यत्वात्, शब्दः अनित्यः न हि अभिनवस्य शब्दस्य वृद्धव्यवहार परंपरया स्वाभाविकं प्रत्यायकत्वं शक्यते ग्रहीतुम्। तत्र अयं शब्दः अभिनवः शब्दः तस्य वृद्धव्यवहार परंपरया स्वाभाविकं प्रत्यायकत्वं शक्यते ग्रहीतुम्। शब्दस्तावत् अभिनवः नूतनः, वृद्धव्यवहार परंपरया स्वाभाविकं प्रत्यायकत्वं कथं ग्रहीतुं शक्यते? नूतनः शब्दः, शब्दस्तु आगन्तुकः अनित्यः, तस्य वृद्धव्यवहार परंपरया नाम वृद्धानां यः व्यवहारः तत्परंपरया स्वाभाविकं प्रत्यायकत्वं कथं वक्तुं शक्यते? पूर्ववृद्धाः, तत्पूर्ववृद्धाः एते सर्वेपि
इमं शब्दम् अस्मिन् अर्थे प्रयुञ्जते एते शब्द सर्वेपि इमं शब्दम् अस्मिन् अर्थे तत्र अस्मिन् अर्थे उपयुञ्जते इति तु कथं भवता ज्ञातुं शक्यते शब्दः एव नूतनः शब्दः एव नूतनः स्वाभाविकं प्रत्यायकत्वं शक्यते ग्रहीतुम् अगृहीतम् अपि चेत् स्वभावतः चक्षुरादिवत् प्रत्यायेत् अगृहीतम् अपि चेत् तत्र शब्दस्तावत् अनित्यः अनित्यस्य शब्दस्य स्वाभाविक प्रत्यायकत्वं कथं वक्तुं शक्यते न अगृहीतमपि स्वभावतः चक्षुरादिवत् प्रत्यायेत् प्रथमश्रवणे प्रत्याय तत्र वदति प्रत्यायकत्वं न गृहीतं शब्दः नूतनः तस्य स्वाभाविकं प्रत्यायकत्वं न गृहीतं तथापि शब्दः चक्षुरादिवत् स्वभावतया प्रत्यायति ज्ञापयति बोधयति शब्दस्य स्वाभाविकं बोधकत्वं न ज्ञातं मया तथापि वस्तुतः तत्र वर्तते यथा चक्षुः अस्ति यथा चक्षुः स्वभावतः अर्थप्रत्यायकं मया न ज्ञायते इदं चक्षुषि स्वाभाविकम् अर्थप्रत्यायकत्वम् अस्ति इति मया न ज्ञायते तथापि चक्षुः अर्थं प्रत्याययति किल तथापि चक्षुः अर्थं प्रत्याययति मया इदं अत्र क्लेशः नास्ति किल तद्वत् शब्दस्य अर्थप्रत्यायकत्वं स्वाभाविकम् अहं न जानामि तथापि शब्दः अर्थं प्रत्याययति चेत् तर्हि प्रथमश्रवणे प्रत्यायेत् प्रथमवारं शब्दः श्रुतः तस्य प्रत्यायकत्वं मया न ज्ञातं प्रत्यायकत्वं नाम शक्तिः नैयायिकादिभिः शक्तिः इत्युच्यते एतैः प्रत्यायकत्वम् इत्युच्यते मया अस्य शब्दस्य अयम् अर्थः इति ज्ञातं प्रप्रथमम् एकः शब्दः श्रूयते तदानीमपि प्रत्यायनं भवतु प्रथमश्रवणे प्रत्यायेत् तस्माद् अनित्यत्वे शब्दस्य देवदत्तादिशब्दवत् पुरुषकृतमेव प्रत्यायकत्वम् आपद्यते शब्दः अनित्यश्चेत् देवदत्तादिशब्दवत् पुरुषकृतमेव प्रत्यायकत्वम् आपद्यते देवदत्तादिशब्दः यथा अनित्यः तस्य प्रत्यायकत्वमपि अनित्यं किल देवदत्तः इति कस्यचित् नाम करोति कश्चित् स शब्दः अनित्यः तस्य प्रत्यायकत्वमपि अनित्यं तेन पुरुषेण मम पुत्रः देवदत्त इति देवदत्तशब्देन ज्ञातव्यः इति परिभाषा क्रियते परिभाषा वा काचन परिभाषा क्रियते इति मन्यताम् अन्येन सर्वेणापि देवदत्तः इत्युच्यते अस्माकं पाठशालायां पठनकाले कश्चन सखा आसीत् तस्य नाम वरदः इति नाम बहुकालात् पूर्वं वदामि 45 वत्सरेभ्यः प्राक् वदामि मम तेन ज्ञातुं शक्यते बहु वयः जातम् तस्मिन् समये तस्य वयः सः भवति वरदः इति सः श्यामः भवति अन्यैः सर्वैरपि तस्य नाम सहस्राक्षः इति कृतं सहस्राक्षः नाम तमिळ् भाषायां कण्णायिरम् इति सहस्राक्ष इति नामकरणं कृतम् एकस्मिन् दिने तस्य पिता आगतः सः पृष्टवान् मम पुत्रः अत्र पठति तं द्रष्टुम् आगतः इति उक्तवान् अन्यः छात्रः उक्तवान् नाम किं भोः वरदः इति नाम उक्तम् तथा कोऽपि कस्यां कक्ष्यायां तथा कोऽपि नास्ति इति अयम् उक्तवान् अयं तादृशः कोऽपि नास्ति पुनः उक्तवान् तत्र सः उक्तवान् मम ग्रामः भवति आर्काड् पार्श्वे ग्रामनाम अपि उक्तवान् इदानीं ओ सः वा तस्य नाम तु सहस्राक्ष इति किल इति अयं वदति तत्र पिता एकं नाम स्थापयति तत् नाम अन्यैः वस्तुतः स्वीकर्तव्यं न स्वीक्रियते चेत् किं कुर्मः तस्य इच्छा तद्वत् देवदत्तादिशब्दवत् पुरुषकृतमेव प्रत्यायकत्वं पिता अयं शब्दः औम् अर्थं बोधयतु इति सः किं भवति इच्छति तावदेव
कथं पुनः अनित्यत्वं शब्दस्य शब्दः अनित्यः इति भवता उच्यते किल कथम् अनित्यत्वं प्रयत्न अनभिव्यङ्ग्यत्वे सति तदनन्तरम् उपलब्धेः घटादिवत् तज्जन्यत्वम् अध्यवसीयते तत्र प्रयत्न अनभिव्यङ्ग्यत्वे सति तत्र मम तालु कंठ ओष्ठादिकम् अस्ति किल तत् सहकारेण प्रयत्नः क्रियते सहकारेण मया प्रयत्नः क्रियते तेन प्रयत्नेन ताल्वादिभिः शब्दः अभिव्यज्यते इति सिद्धान्तः परन्तु तथा अभिव्यङ्ग्यत्वं शब्दस्य नास्ति परन्तु प्रयत्नानन्तरम् उपलभ्यते कर्मैके तत्र दर्शनात् प्रयत्नानन्तरं शब्दः उपलभ्यते इदानीम् अहं ब्रवीमि किञ्चित् मम प्रयत्नानन्तरम् अयं शब्दः उपलभ्यते यत् प्रयत्नानन्तरम् उपलभ्यते तत् अनित्यमेव घटादिकं कुलालप्रयत्नानन्तरं घटादिकं कुलालादि प्रयत्नानन्तरम् उपलभ्यते तर्हि प्रयत्नजन्यमेव भवति इति प्रयत्न अनभिव्यङ्ग्यत्वे सति प्रयत्नानन्तरम् उपलभ्यमानत्वात् घटादिवत् प्रयत्नजन्यः यथा घटः तथा प्रयत्नजन्यः शब्दः शब्दस्य अनित्यत्वं वदति अन्यथा यदि शब्दो न जन्यः यदि शब्दः न तत्र तु सावधानं प्रयुक्तं प्रयत्न अनभिव्यङ्ग्यत्वे सति इति सिद्धान्ति कदाचित् वक्ष्यते किल प्रयत्न व्यङ्ग्यः इति वदति किल तदर्थं वदति प्रयत्न अनभिव्यङ्ग्यत्वे सति इति वदति प्रयत्न अनभिव्यङ्ग्यत्वे सति इति वदति अत्र अन्यथा किमिति तदनन्तरमेव उपलभ्यते न पूर्वम् अन्यथा किमिति तदनन्तरमेव उपलभ्यते न पूर्वम् इति उपलब्धस्य च द्रागेव तिरोभावात् विनाशित्वम् अध्यवसीयते तत्र पश्यतु यदि शब्दो नित्यः तर्हि प्रयत्नात् पूर्वं कुतः न उपलभ्यते अनन्तरं विनाशित्वमपि ज्ञायते द्रागेव तिरोभावः दृश्यते झटित्येव इदानीं शब्दः उपलब्धः अनन्तरं न उपलभ्यते तद् गुरुः किमपि प्रतिपादयति आचार्यः किमपि प्रतिपादयति चेत् कदाचित् अयं किं करोति कदाचित् भोः पुनः वदन्तु मया न ज्ञायते इति वदति किल अयं शब्दः यदि नित्यः तर्हि किमर्थं पुनः वदन्तु इति वदति शब्दः अस्ति किल अतः विनाशित्वं न च असद्धम् अनभिव्यङ्ग्यत्वं सावधानं प्रयुक्तं प्रयत्न अनभिव्यङ्ग्यत्वे सति इति तद् हेतुः सः प्रयत्न अनभिव्यङ्ग्यत्वे सति प्रयत्नानन्तरं निष्पाद्यमानत्वात् प्रयत्नानन्तरम् उपलब्धेः इत्युक्तम् अत्र प्रश्नः क्रियते प्रयत्नानन्तरम् उपलब्धेः इत्युक्तं किल तद्भवतु अहं स्वीकरोमि प्रयत्न अनभिव्यङ्ग्यत्वं कथम् इति चेत् अभिव्यक्ति अयोगात् इदं प्रकरणम् अत्यन्तम् उपपादकं प्रकरणम् अस्ति प्रयत्नेन अभिव्यक्तिर्भवति किल प्रयत्नेन अभिव्यञ्जनं प्रतिबन्धक निरासेन भवति संस्कारेण संस्कार विशेष आधानेन वा भवति प्रयत्नेन अभिव्यङ्ग्यत्वं नाम प्रतिबन्धक निरास द्वारा भवति वा संस्कार विशेष आधानेन भवति वा पश्यतु लोके दीपः प्रतिबन्धक निरासेन अभिव्यक्तिं करोति तिमिरादि प्रतिबन्धक तत्र तमः भवति तमो रूपं प्रतिबन्धकं निरस्यति दीपः अतः दीपः घटादेः अभिव्यञ्जकः भवति वा संस्कार विशेष आधानम् अपि भवति संस्कार विशेष आधानेन अभिव्यक्तिरपि भवति उदाहरणं किं भवति स्वयमेव वदति पश्यामः न तावत् प्रतिबन्ध निरासः प्रतिबन्धक अनुपलब्धेः किं प्रतिबन्धकमत्र उपलभ्यते स्तिमिताः वायवः श्रोत्रम् आच्छाद्य अवस्थिताः शब्दोपलब्धिं प्रतिबध्नन्ति वायवः स्तिमिताः भवन्ति श्रोत्रम् आच्छाद्य अवस्थिताः एते वायवः स्तिमिताः तत्र स्तिमिताः नाम वर्तमानाः इत्यर्थः श्रोत्रम् आच्छाद्य अवस्थिताः श्रोत्रदेशे भवन्ति शब्दोपलब्धिं प्रतिबध्नन्ति तत्र
श्रोत्रदेशे वायवः स्थित्वा अन्यत्र वर्तमानः वायवः स्तोत्रदेशम् आगत्य तत्र व्याप्य तिष्ठन्ति, शब्दोपलब्धिं प्रतिबध्नन्ति। तेषु प्रयत्नोत्थापितैः कौष्ठ्यैर्वायुभिः उत्सारितेषु उपलभ्यते शब्दः। तत्र प्रयत्नेन अस्माभिः कौष्ठ्यवायवः, कोष्ठ कौष्ठ्य तद्धितप्रयोगः, कौष्ठ्यवायवः प्रयत्नेन उत्थाप्यन्ते। उत्थाप्यन्ते चेत् श्रोत्रस्थ स्थिमिताः वायवः उत्सारिताः भवन्ति। उत्सारिताः भवन्ति तदानीं शब्दः उपलभ्यते, तदानीं शब्दः ज्ञायते। तत्र ज्ञायते। अत्र अयम् आशयः, अस्माकं पुरतः कश्चन जनः वरीवर्ति, अस्माकं पुरतः कश्चन जनः वर्तते इति मन्यताम्। पुरतः कश्चन जनः वर्तते, पुरतः कश्चन जनः वर्तते, तस्य श्रोत्रदेशे स्थिमिताः वायवः सन्ति। ते वायवः शब्दोपलब्धिं प्रतिबध्नन्ति। अयं किं करोति? शब्दं न जनयति। अयं द्वितीयः पुरुषः शब्दं न जनयति। किं करोति? तत्र कौष्ठ्यवायुभिः तान् वायून् अपसारयति। कौष्ठ्यवायवः अपसारयन्ति इत्युक्तौ तत्र त्वया किं क्रियते? प्रयत्नः क्रियते। प्रयत्न उत्थापितैः कौष्ठ्यैः वायुभिः तेषु उत्सारितेषु वायुषु, श्रोत्रस्थवायुषु उत्सारितेषु शब्दः उपलभ्यते, प्रतिबन्धकनिरासः क्रियते। तर्हि पृच्छति, सर्वे शब्दाः सर्वगताः श्रोत्रं प्राप्य अवस्थिताः प्रतिबन्धकेषु उत्सारितेषु युगपत् श्रूयेरन्। पश्यतु, शब्दाः सर्वगताः। गकारः अस्ति, गकारः विभुः इति स्वीक्रियते। गकारः ककारः सर्वेपि शब्दाः, सर्वेपि शब्दाः। तत्र न्यायमुक्तावल्याम् उत्पन्नः को विनष्टः कः इत्यस्ति किल। न्यायमुक्तावल्याम् अन्तिमश्लोकः, उत्पन्नः को विनष्टः कः इति बुद्धेरनित्यता तस्मादनित्या एवेति वर्णाः सर्वे मतं हीनः इति वदति। उत्पन्नः ककारः, नष्टः ककारः इति प्रतीतिबलात्। परन्तु ग्रन्थेषु सोऽयं गकारः इत्येव लिख्यते। कुतः ककारः इति न लिख्यते ज्ञायते वा? तत्र कः इत्यस्य अन्यः अर्थः वर्तते। कः इत्युक्तौ जिज्ञासा विषयः इत्यर्थः। भ्रमः भवति, अतः एव गकार सोऽयं गकारः इति लिख्यते इति मया ज्ञातम्। अस्तु, खकारः लिखितुं न शक्यते, महाप्राणः भवति। अनन्तरं खशब्दस्यापि अन्यः अर्थः अस्ति। पश्यन्तु, सर्वे शब्दाः एवमपि वक्तुं शक्यते। कं नाम जलं, खं नाम इन्द्रियम् आकाशः, अन्यः अर्थः भवति, अतः गकारः इत्युक्ते। अस्तु, इदानीं प्रसक्तं वदामि। शब्दाः सर्वगताः, ते सर्वेपि ते शब्दाः श्रोत्रं प्राप्य स्थिताः। सर्वे शब्दाः, न केवलं गकारः, क ख ख ग घ सर्वेपि शब्दाः सन्ति किल। तर्हि प्रयत्नेन वायवः उत्थापिताः श्रोत्रदेशे वर्तमानान् वायून् अपसारयन्ति चेत् तर्हि गकारमात्रं किमर्थं श्रूयते? सर्वे शब्दाः श्रूयन्ताम्। एवं केवलं फूत्कारेणापि शब्दः श्रोतुं शक्यते। न तत्र तु विलक्षणप्रयत्नः इति तेन वक्तुं शक्यते। विलक्षणप्रयत्नः इति उच्यतां, चिन्ता नास्ति। परन्तु प्रश्नः कः? रामः इति कश्चन वदति, रामः इति कश्चन वदति, वचनं समीचीनं किल। रामः इति उच्यते चेत् श्रोता रामः इति किल शृणोति। कृष्णः, गोविन्दः, मुकुन्दः, घटः, पटः, कुड्यं, कुसुमं सर्वं न शृणोति किल। यदि दीपः स्थाप्यते चेत् घटमात्रं दृश्यते वा? सर्वं दृश्यते। दीपस्य पार्श्वे यद्यस्ति सर्वं दृश्यते। प्रतिबन्धकनिरासः भवति चेत् सर्वं किल अभिव्यज्यते। अत्र तु सर्वे शब्दाः श्रूयन्ते वा न? युगपत् श्रूयेरन् प्रश्नः ज्ञायते किल।
अथ आधानं तत्रापि त्रैविध्यं संस्काराधानं करोति अभिव्यक्तिर्नाम संस्कार आधानम् इति चेत् तद् त्रैविध्यं भवति शब्दस्य संस्कारो वा श्रोत्रस्य संस्कारो वा उभयोः संस्कारो वा कौष्ठ्या वायवः शब्दं संस्कुर्वन्ति वा श्रोत्रं संस्कुर्वन्ति वा उभयोः संस्कारं कुर्वन्ति इति चेत् शब्दस्य चेत् तस्य एकत्वात् सर्वगतत्वात् अनवयवत्वेन अवयव संस्कारायोगात् तत्र शब्दः संस्क्रियते शब्दः एकः सर्वगतः अनवयवः अवयवरहितः इदं मोत्तं केषां मते मीमांसकमते मनसि स्थापनीयं सर्व शब्दः सर्वगतः एकः अनवयवः तर्हि संस्कारः इत्युक्ते अवयवसंस्कारः इति वक्तुं न शक्यते अवयवसंस्कारो नाम इदानीम् एकम् उदाहरणं वदामि तत्र अवयवसंस्कारो नाम लड्डु अस्ति किल लड्डु उपरि किं भवति कैश्यूनट् स्थाप्यते तस्य संस्कृतभाषायां नाम अहं न जानामि कैश्यूनट् स्थाप्यते ते पदार्थाः अवयवेषु भवन्ति लड्डु इति पदार्थे लड्डु इति अभिख्ये पदार्थे तत्र तत्र अवयवेषु एते कैशू नट् सन्ति तत्र किं भवति अवयवेषु संस्कारं जनयन्ति तत् सम्बन्धेन लड्डु किञ्चित् इतोपि मधुरं भवति इति मन्यताम् इतोपि मधुरं भवति इति परन्तु केचन कैशनट् द्वारा एव लड्डु निर्मान्ति तद्विषये त्यजन्तु किल अधुनातनकाले सर्वम् अस्ति तत्र उभयोः मध्ये प्रतिद्वन्द्विता भवति महद्युद्धं प्रचलति भोजनस्य व्याधेश्च विविधं भोजनं भवति विविधव्याधयः भवन्ति प्राचीनकाले एव नासन् किल अस्तु तत्र शब्दः अनवयवः यदि सावयवः भवति तर्हि तत्र संस्कारः कर्तुं शक्यते अवयवसंस्कारः कर्तुम् अस्मिन् अवयवे संस्कारः कृतः इति मया लड्डु उदाहरणम् उक्तम् अनावश्यकम् अस्माकं शरीरम् अस्ति अस्माकं शरीरे संस्कारः क्रियते संस्कारो नाम कः इति चेत् अस्माकं हस्ते कश्चन चिकित्सा विशेष क्रियते सोऽपि संस्कारः एव सावयवे अस्मिन् शरीरे हस्ते वा पादे वा कुत्रचित् संस्कारः क्रियते चिकित्सा क्रियते तर्हि अवयवे संस्कारः क्रियते किल तत्र हस्ते संस्कारः क्रियते चेत् किं भवति शरीरं संस्कृतं भवति अन्यथा किमर्थं हस्ते करोति इति तथा वक्तुं न शक्यते अतः किं कर्तव्यं शरीरं शब्दः नित्यः सर्वगतः एकः तत्र अवयवसंस्कारः न भवितुमर्हति सम्पूर्णस्य संस्कारः इति वक्तव्यं सम्पूर्णस्य संस्कारः इति वक्तव्यम् उच्यते चेत् तत्र सृघ्नस्थैः वायुभिः संस्कृतः शब्दः सृघ्न इति देशविशेषः तत्र वायवः सन्ति तैः संस्कारः जातः शब्दस्य इदानीं शब्दस्तु संस्कृतो जातः किल तर्हि चेन्नै मध्येपि उपलभ्यते पाटलीपुत्रेपि उपलभ्येत तदिदम् उक्तं तत्र सर्वैः प्रतीयेत इदं वार्तिकं तत्र सर्वैः प्रतीयेत सर्वैरपि प्रतीयेत सृघ्नस्थवायुना शब्द संस्कृतः इति कृत्वा सृघ्न प्रदेशे वर्तमानैः जनैः शब्दः उपलभ्येत इति वक्तुं न शक्यते अवयवाभावात् यदि अवयवः भवति शब्दस्य सः अवयवः सृघ्नदेशे वर्तते सः अवयवः अत्र संस्कृतः इति कृत्वा सः अवयवः यत्र अस्ति तत्रैव श्रूयते इति वक्तुं शक्यते शब्दस्य तु अवयवो नास्ति श्रोत्र संस्कार पक्षेपि अयमेव दोषः श्रोत्रं संस्क्रियते इति चेत् अयमेव दोषः यदि काणाद कापिल वैदिक मतेन आकाशम् अहंकारः दिग्वा श्रोत्रं तत्र वदति श्रोत्र संस्कार पक्षेपि
अयमेव दोषः श्रोत्रं संस्क्रियते इति कश्चन पक्षः वर्तते श्रोत्रं संस्क्रियते इति कश्चन पक्षः वर्तते तस्मिन् पक्षेपि अयमेव दोषः भवति श्रोत्रं नाम किं भवति आकाशमेव दिक् वा अस्य मते दिक् श्रोत्रं दिशश्रोत्रम् इति श्रुतिबलात् सुचरितमिश्राणां मते तु आकाशश्रोत्रं नैयायिकमते आकाशश्रोत्रम् इति भवतु तत्रापि श्रोत्रं निरवयवमेव भवति श्रोत्रस्य अवयवः नास्ति श्रोत्रं संस्क्रियते चेत् आकाशं संस्क्रियते सर्वस्य तत्र आकाशस्य सर्वत्र विद्यमानत्वात् सर्वैरपि श्रूयेत अयं रामः इति शब्दः अत्र उच्चारितः सर्वैरपि श्रूयेत तदेव वदति तदेव उपपादनं करोति काणादमते श्रोत्रम् आकाशं कापिलमते श्रोत्रम् अहङ्कारिकम् अहङ्कारात् किल भवति सांख्यमते वैदिकमतं किम् अस्ति दिक् श्रोत्रम् अयं स्वकीयमतं वैदिकमतम् इति वदति वैदिकमतं यतः मीमांसकः अवैदिकमतम् इति वदति वा स्वमतं वैदिकमतेन आकाशम् अहङ्कारः दिक् वा श्रोत्रम् तस्य एकत्वात् सर्वगतत्वात् अनवयवत्वाच्च सर्वपुंसाम् एकमेव श्रोत्रं स्यात् सर्वेषाम् एकमेव श्रोत्रं भवति तर्हि एकदेशस्थैः ध्वनिभिः संस्कृतं श्रोत्रं कुत्रचित् काञ्चीपुरे ध्वनिः कृतः ध्वनिना शब्दस्य संस्कारो जायते अग्रेपि मया स्पष्टीक्रियते ध्वनिः अन्यः वर्णात्मकः शब्दः अन्यः ध्वनिस्तु शब्दः न इति एतेषां सिद्धान्तः नैयायिकः लिखति वर्णात्मकः ध्वन्यात्मकश्च इति शब्दोद्विविधः इति वदति तत्र काञ्चीपुरस्थैः ध्वनिभिः श्रोत्रं संस्कृतं तत्र वर्तमानस्य श्रोत्रं संस्कृतम् इति न जगति तले एकमेव श्रोत्रं वर्तते तत् संस्कृतं जातम् इति तर्हि अन्यत्र वर्तमानैः सर्वैरपि अन्यत्र वर्तमानानां सर्वेषापि श्रोत्रं संस्कृतम् इति कृत्वा संस्कारो जातः इति कृत्वा इमं रामशब्दं सर्वेपि लोके शृणुयुः इति तदिदम् आकाशश्रोत्रपक्षे च इत्यादिना श्रोत्रादेर्यमे वदिक् इति दर्शितं वार्तिके इदं तु अनन्तरं वदामि